गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् गाण्डीवं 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 स्रंसते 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 हस्तात् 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 गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते त्वक्चैव परिदह्यते त्वक्चैव परिदह्यते त्वक्चैव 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 परिदह्यते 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 त्वक्चैव परिदह्यते त्वक्चैव परिदह्यते त्वक्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं शक्नोम्य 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 वस्थातुं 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 न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव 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 च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः।